श्रीमद् वाल्मीकिरामायणम् अरण्यकाण्डम् द्वाविंशः सर्गः। शूर्पणखां समाश्वास्य खरो दूषणं प्रति सेनां सन्नाहयितुम् आदिश्यानायित अतिरोहं चतुर्दशसहस्र राक्षसामे सेनया युद्धाय प्रतिष्ठते। एवमादर्शितशूरः शूर्पणख्याखरस्ततः उवाच रक्षसां मध्ये करः करतरं वचः। तवापमानमप्रभव क्रोधो यमतुलो मम न शक्यते धारयितुं लवणाम्ब इवोल्बनाम् न रामं गणये वीर्यान् मानुषं क्षीणजीवितम् आत्मदुश्चरितैः प्राणान् हतो योद्य विमोक्ष्यते। बाष्पसन्धार्यतामेष सम्भ्रमश्च विमुच्यताम् अहं रामं सह भ्रात्रा नयामि यमसाधनम्। परश्वदहतस्याद्य मन्दप्राणस्य भूतले रामस्य रुधिरं रक्तम् उष्णं प्रापास्यसि राक्षसी। सम्प्रहृष्टवच श्रुत्वा खरस्य वदनाच्युतं प्रशशंस पुनैर्माक्यार् भ्रातरं राक्षसाम्बरं तया परुषितः पूर्वं पुनरेव प्रशंसितः। अब्रवीत् दूषणं नाम करसेनापतिं तदा चतुर्दशसहस्राणि मम चित्तानुवर्तिनां राक्षसां भीमवेगानां समरेष्वनिवर्तिनां नीलजीमूतवर्णानां घोराणां क्रूरकर्मणां लोकहिंसाविहारिणां बलिनाम् उग्रतेजसां तेषां शार्दूलदर्पाणां महास्यानां महौजसां सर्वोद्योगमुदीर्णानां राक्षसां सौम्यकारय उपस्थापय मे क्षिप्रं रथं सौम्य धनूंषि च शरांश्च चित् खड्गांश शक्तिश्च विविधाश्रिताः। अग्रे निर्यातुमिच्छामि पौलस्त्यानां महात्मनां वदार्थं दुर्विनीतस्य रामस्य रणकोविद इति तस्य ब्रुवाणस्य सूर्यवर्णं महारथं तदश्वै शबलैर्युक्तम् आचक्षेत दूषणः तं मे ऋषिकाराकारं तप्तकाञ्चनभूषणं हेमचक्रमसंभादं वैदूर्यमयकूभरम् मत्स्यैः पुष्पैर्ध्रुमैः शैलैश्चन्द्र क्रान्तैश्च काञ्चनैः माङ्गल्यैः पक्षिसङ्गैश्च ताराभिंश समावृतं ध्वजनिसृशसम्पन्नं किङ्किणीवरभूषितं मदश्वयुक्तं सोमर्पाय दारुरोह करस्तदां निशाम्य तु रथस्थं तं राक्षसा भीमविक्रमाः तस्तु सम्परिवार्यैनं दूषणं च महाबलं खरस्तु तन्महत्सैन्यं रथचर्मायुधस्वजं निर्याते यब्रवीत् प्रेक्ष्य दूषणः कर सर्वराक्षसान् ततस्तद्राक्षसं सैन्यं घोरचर्मायुधध्वजं निर्जगामजनस्थानान् महानादं महाजवं मुद्गरैः
पट्टिशैः शूलैः सुतीक्ष्णैश्च परश्वदैः गदासि मुसलैर्वज्रैः गृहीतैर्भीमदर्शनैः राक्षसानां सुघोराणां सहस्राणि चतुर्दश निर्यातानि जनस्थानात् खराचित्तानुवर्तिनाम् तां निर्धावतो दृष्टा राक्षसान् भीमदर्शनान् करस्यातरतः किञ्चित् जगाम तदनन्तरं ततश्चाञ्छबलान् अश्वान् तप्तकाञ्चन भूषितान् खरस्य मतमाज्ञाय सारथिः पर्यचोदयन् चोदितो रथः शीघ्रं खरस्य रिपुघातिनः शब्देनापूरयामास दिश सम्प्रतिशस्तथा प्रवृद्धमन्युत्सु करकरो रिपोर्वधार्थं स्वरितो यतान्तकः अचूचुतत्सारथि सारथिमुन्नदन् पुनर्महाबलो मेघैवाश्मवर्षवान् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे द्वाविंशः सर्गः।